तुष्टावाष्टतनुं हृष्टः प्रफुल्लनयनाचल मौळावञ्जलिमाधाय वदन् जय जयेति च। भार्गव उवाच त्वं भाभिराभिरभिभूय तमः समस्तमस्तं न यस्यभिमतानि निशाचराणां देदीप्यसि दिवमणि गगनीहिताय लोकत्रयस्य जगदीश्वर तन्नमस्ते। लोकेति वेळमतिवेळमहामहोभिर्निर्भासिकौ च गगनेऽखिललोकनेत्र विद्राविताखिलतमा सुतमोहिमांशो पीयूषपूरपरिपूरित तन्नमस्ते। त्वं पावने पथि सदा गतिरप्युपास्यः कस्त्वां विना भुवन जीवन जीवतीह। स्तब्धप्रभञ्जन विवर्धित सर्वजन्तो सन्तोषिता हि कुलसर्वगवै नमस्ते। विश्वैकपावकनतावकपावकैक शक्तेरिते मृतवतामृतदिव्यकार्यम् प्राणित्यदो जगदहो जगदन्तरात्मं स्त्वं पावकः प्रतिपदं शमदो नमस्ते। पानीयरूप परमेश जगत्पवित्र चित्रातिचित्र सुचरित्र करोसि नूनम् विश्वं पवित्रममलं किल विश्वनाथ पानीयगाहनत एतदतो नतोऽस्मि। आकाशरूप बहिरन्तरुतावकाशदाना विकस्वर महेश्वर विश्वमेत त्वत्तः सदा सदय संश्वसिति स्वभावात् सङ्कोचमेति भवतोऽस्मि नतस्ततस्त्वाम्। विश्वम्भरात्मक बिभर्षि विभोत्र विश्वं को विश्वनाथ भवतोऽन्यतमस्तमोरिः सत्त्वं विनाशय तमो मम चाहि भूष स्तव्यात् परः परपरं प्रणतस्ततस्त्वाम्। आत्मस्वरूप तव रूप परम्पराभिराभिस्ततं हर चराचर रूपमेत सर्वान्तरात्मनिलय प्रतिरूप रूप नित्यं नतोऽस्मि परमात्मजनोष्टमूर्ते। इत्यष्टमूर्तिभिरिमाभिरबन्धबन्धो युक्तः करोषि खलु विश्वजनीनमूर्ते। एतत्ततं सुविततं प्रणत प्रणीत सर्वार्थसार्थ परमार्थ ततो नतोऽस्मि। अष्टमूर्त्यष्टकेनेथं परिष्टुत्येति भार्गवः भर्गं भूमिमिलन्मौलिः प्रणनाम पुनः पुनः। इति शिवमहापुराणे रुद्रसंहितायां युद्धखण्डे 50तमोऽध्याये शुक्राचार्यकृत अष्टमूर्त्यष्टकं सम्पूर्णम्।
श्रीगणेशाय नमः। यमनियमाद्यङ्गयुतेर्योगैर्यत्पादपङ्कजं द्रष्टुं प्रयतन्ते मुनिवर्यास्तमहं प्रणमामि चन्द्रचूडालम्। यमगर्वभञ्जनचणं नमतां सर्वेष्टदानधौरेयं शमदमसाधनः सम्पल्लभ्यं प्रणमामि चन्द्रचूडालम्। यं द्रोणबिल्वमुख्यैः पूजयतां त्वारिमत्तमातङ्गाः कण्ठे लसन्ति विद्यास्तमहं प्रणमामि चन्द्रचूडालम्। नलिनभवपद्मनेत्रप्रमुखामर सेव्यमानपदपद्मं नतजनविद्यादानप्रवणं प्रणमामि चन्द्रचूडालम्। नुतिभिर्देववराणां मुखरीकृतमन्दिरद्वारं स्तुतमदिमवाक्तिभिः सततं प्रणमामि चन्द्रचूडालम्। जन्तोस्तव पादपूजनकरणात् करपद्मगाः पुमर्था स्युः मुरहरपूजितपादं तमहं प्रणमामि चन्द्रचूडालम्। चेतसि चिन्तयतां यत्पदपद्मं सत्वरं वक्त्रा निस्सरति वाक्सुधामातमहं प्रणमामि चन्द्रचूडालम्। नम्राज्ञानतमस्तति दूरीकरणाय नेत्रलक्ष्माद्यः धत्तेऽग्निचन्द्रसूर्यांस्तमहं प्रणमामि चन्द्रचूडालम्। अष्टकमेतत्पठतां स्पष्टतरं कष्टनाशनं पुंसाम् अष्टददातिः सिद्धिरिष्टसमष्टिश्च चन्द्रचूडालः। इति शृङ्गेरी श्रीजगद्गुरु श्रीसच्चिदानन्द शिवाभिनव नृसिंहभारती स्वामिभिः विरचितं श्रीचन्द्रचूडालाष्टकं सम्पूर्णम्। श्रीगणेशाय नमः। ईश्वरं शरणं यामि क्रोध मोहादिपीडितः अनाथं पतितं दीनं पाहि मां परमेश्वर। प्रभुस्त्वं जगतां स्वामिन् वश्यं सर्वं तवास्ति च अहमज्ञो विमूढोऽस्मि त्वां न जानामि हे प्रभो। ब्रह्मा त्वं च तथा विष्णुस्त्वमेव च महेश्वरः तव तत्त्वं न जानामि पाहि मां परमेश्वर। त्वं पिता त्वं च मे माता त्वं बन्धुकरुणानिधे त्वां विना न हि चान्योऽस्ति मम दुःस्वविनाशकः। अन्तकाले त्वमेवासि मम दुःखविनाशकः तस्माद् वै शरणोऽहं ते रक्ष मां हे जगत्पते। पिता पुत्रादयः सर्वे संसारे सुखभागिनः विपत्तौ परिजातायां कोऽपि वार्तां च पृच्छति। कामक्रोधादिभिर्युक्तो लोभमोहादिकैरपि तान् विनश्यात्मनो वैरीन् पाहि मां परमेश्वरः।
अनेके रक्षिता पूर्वं भवता दुःखपीडिताः क्व गता ते दयाचाद्य पाहि मां हे जगत्पते। न त्वां विना कश्चिदस्ति संसारे मम रक्षकः शरणं त्वां प्रपन्नोऽहं त्राहि मां परमेश्वर। ईश्वर प्रार्थनास्तोत्रं योगानन्देन निर्मितं यः पठेत् भक्तिसंयुक्तः तस्यैष सम्प्रसीदति। इति श्रीयोगानन्दतीर्थविरचितम् ईश्वरप्रार्थनास्तोत्रं सम्पूर्णम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहितं मनो भूत्वा शृणुष्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेव निषेवितः मृत्युञ्जयो महादेव प्राच्यां मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजप्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोऽपि तु दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतुः। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतुः। पाशाभयभुज सर्व रत्नाकरनिषेवित वरुणात्मा महादेवा पश्चिमे मां सदावतुः। गदाभयकर प्राणनायक सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्कर पातु सर्वदा। शङ्खाभयकरस्थो मां नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्वविद्यानामधिनायक ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतुः। शिरो मे शङ्कर पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेश स्त्रीनेत्रो लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः।
नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतुः मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषण पिनाकी मत्करो पातु त्रिशूली हृदयं मम पञ्चवक्त्रस्तनौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्य सदाशिवा गिरीश पातु मे भार्यां भवः पातु सुतान् मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितम् यः पठेत् शृणुयात् नित्यं श्रावयेत् सुसमाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमसौ जयति सर्वदा अणिमादिगुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षय्यं लभते सौख्यम् इह लोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्
मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। गौरी मनोहर सुरासुरमौनिवृन्दा संसेविताङ्घ्रियुग चन्द्रकलावतंसा कैलासवास करुणाकर भक्तबन्धो श्रीशैलवास चरणं शरणं तवास्मि। भक्तार्तिहार भवबन्ध विनाशकेश दिव्यापगाकलित कान्त जटाकलाप शेषाहि भूष वृषवाहन व्योमकेश श्रीशैलनाथ चरणं शरणं तवास्मि। भृङ्गीश सेवित गणेश कुमारताता मृत्युञ्जय त्रिपुरदतानव भेदकारिन् पाणवपात मृद डमरुकात्रशूल श्रीशैलवास चरणं शरणं तवास्मि। नागेन्द्र चर्म वसनाग्नि रवीन्दुनेत्र नारायणी प्रिय महेश नगेश शम्भो मौनि प्रियाश्रित महाफलदोग्ररूपा श्रीशैलनाथ चरणं शरणं तवास्मि। सर्वार्तिभञ्जन सदाशिवदानवारे पार्थप्रहार कलितोत्तममूर्धभाग यक्षेश सेवित पदाब्ज विभूतिदायिन् श्रीशैलवास चरणं शरणं तवास्मि। श्रीभ्रामरीश मदनान्तक कृत्तिवासा सर्पास्तिरुण्डकलितामल हारधारिन् भूतेश खण्ड परसो भवबन्धनाशा श्रीशैलनाथ चरणं शरणं तवास्मि। सर्वागमस्तुत पवित्र चरित्रनाथा यज्ञप्रिय प्रणत देवगणोत्तमाङ्गा कल्पद्रुम प्रसव पूजित दिव्यपादा श्रीशैलवास चरणं शरणं तवास्मि। शम्भो गिरीश हर शूलधरान्धकारे श्रीशैलनाथ भ्रमराम्बिकया समेत श्रीपार्वती दयित साक्षिगणाधिपेड्या श्रीशैलनाथ चरणं शरणं तवास्मि। श्रीशैलं शिखरेश्वरं गणपतिं श्रीहाटकेशं पुनः सारङ्गेश्वर बिन्दुतीर्थममलं घण्टार्कसिद्धेश्वरं गङ्गां श्रीभ्रमराम्बिका गिरिसुतामारामवीरेश्वरं शङ्खं चक्रवराह तीर्थकलितं श्रीशैलनाथं भजे।
हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां जानहेतवे येषु रूपेषु यत्प्रीति तत्तद्रूपं बिभर्षि च सूर्यास्त्वं सृष्टिजनकाधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च काले मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वां च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं वागददेवस्त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुं महेश्वरः इत्येवमुक्त्वा शैलेन्द्रशस्तौ धृत्वा पदाम्बुजम् इत्येवमुक्त्वा शैलेन्द्रशस्तौ धृत्वा पदाम्बुजम् तदुवाच तमाबोध्य चावरुह्य वृषात् शिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेत् भार्यां सुशीलां सुमनोहरम् चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेत् राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुगस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपूते विषादने रणमध्ये महाभीतौ हिंस्रजन्तु समन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः शङ्करस्य प्रसादतः इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे हिमालयकृत शिवस्तोत्रं सम्पूर्णम्।